ॐ नमो देवदेवाय नित्यं भगवतेर्हते श्रीमते पार्श्वनाथाय सर्वकल्याणकारिणे ह्रीं रूपाय धरणेन्द्र पद्मावत्यर्चिताङ्घ्रये सिद्धातिशयकोटिभिः सहिताय महात्मने अट्टे मट्टे पुरोदुष्ट विवट्टे वर्णपङ्क्तिवत् दुष्टान् प्रेतपिशाचादीन् प्रणाशयति तेभिधा स्तम्भय स्तम्भय स्वाहा शतकोटि नमस्कृतः अधमत्कर्मणां दूरा दापतन्तिर्विडम्बना नाभिदेशोद्भवन्नाले ब्रह्मरन्ध्रप्रतिष्ठिते ध्यातमष्टदले पद्मे तत्त्वमेतत्फलप्रदम् तत्त्वमत्र चतुर्वर्णी चतुर्वर्णविमिश्रिता पञ्चवर्णक्रमध्याता सर्वकार्यकरी भवेत् क्षिप् ॐ स्वाहेति वर्णैः कृतपञ्चाङ्गरक्षणः योऽभिध्यायेदिदं तत्त्वं वस्यास्तस्याखिलः श्रियः पुरुषं बाधते बाढं तावत् क्लेशपरम्परा यावन्न मन्त्रराजोऽयं हृदि जागर्ति मूर्तिमान् व्याधिबन्धवधव्याला नलाम्भसम्भवं भयं क्षयं प्रयाति पार्श्वे स नामस्मरणमात्रतः यथा नादमयो योगी तथा चेत्तन्मयो भवेत् तदा न दुष्करं किञ्चित् कथ्यतेऽनुभवादिदम् इति श्रीजीरिकापल्ली स्वामी पार्श्वजिनस्तुतः श्रीमेरुतुङ्गसुरेस्तात् सर्वसिद्धिप्रदायकः जिरापल्ली प्रभुं पार्श्वं पार्श्वयक्षेण सेवितम् अर्चितं धरणेन्द्रेण पद्मावत्या प्रपूजितं सर्वमन्त्रमयं सर्वकार्यसिद्धिकरं परं ध्यायामि हृदयाम्भोजे भूतप्रेतप्रणाशकम् श्रीमेरुतुङ्गसुरीन्द्रः श्रीमत्पार्श्वप्रभो पुरः ध्यानस्थितिं हृदि ध्यायन् सर्वसिद्धिं लभेत् ध्रुवम् ॐ नमो देवदेवाय नित्यं भगवतेर्हते श्रीमते पार्श्वनाथाय सर्वकल्याणकारिणे ह्रीं रूपाय धरणेन्द्र पद्मावत्यर्चिताङ्घ्रये सिद्धातिशयकोटिभिः सहिताय महात्मने अट्टे मट्टे पुरोदुष्ट विवट्टे वर्णपङ्क्तिवत् दुष्टान् प्रेतपिशाचादीन् प्रणाशयति तेभिधा स्तम्भय स्तम्भय स्वाहा शतकोटि नमस्कृतः अधमत्कर्मणां दूरा दापतन्तिर्विडम्बना नाभिदेशोद्भवन्नाले ब्रह्मरन्ध्रप्रतिष्ठिते ध्यातमष्टदले पद्मे तत्त्वमेतत्फलप्रदम् तत्त्वमत्र चतुर्वर्णी चतुर्वर्णविमिश्रिता पञ्चवर्णक्रमध्याता सर्वकार्यकरी भवेत् क्षिप् ॐ स्वाहेति वर्णैः कृतपञ्चाङ्गरक्षणः योऽभिध्यायेदिदं तत्त्वं वस्यास्तस्याखिलः श्रियः पुरुषं बाधते बाढं तावत् क्लेशपरम्परा यावन्न मन्त्रराजोऽयं हृदि जागर्ति मूर्तिमान् व्याधिबन्धवधव्याला नलाम्भसम्भवं भयं क्षयं प्रयाति पार्श्वे स नामस्मरणमात्रतः यथा नादमयो योगी तथा चेत्तन्मयो भवेत् तदा न दुष्करं किञ्चित् कथ्यतेऽनुभवादिदम् इति श्रीजीरिकापल्ली स्वामी पार्श्वजिनस्तुतः श्रीमेरुतुङ्गसुरेस्तात् सर्वसिद्धिप्रदायकः जिरापल्ली प्रभुं पार्श्वं पार्श्वयक्षेण सेवितम् अर्चितं धरणेन्द्रेण पद्मावत्या प्रपूजितं सर्वमन्त्रमयं सर्वकार्यसिद्धिकरं परं ध्यायामि हृदयाम्भोजे भूतप्रेतप्रणाशकम् श्रीमेरुतुङ्गसुरीन्द्रः श्रीमत्पार्श्वप्रभो पुरः ध्यानस्थितिं हृदि ध्यायन् सर्वसिद्धिं लभेत् ध्रुवम् ॐ नमो देवदेवाय नित्यं भगवतेर्हते श्रीमते पार्श्वनाथाय सर्वकल्याणकारिणे ह्रीं रूपाय धरणेन्द्र पद्मावत्यर्चिताङ्घ्रये सिद्धातिशयकोटिभिः सहिताय महात्मने अट्टे मट्टे पुरोदुष्ट विवट्टे वर्णपङ्क्तिवत् दुष्टान् प्रेतपिशाचादीन् प्रणाशयति तेभिधा स्तम्भय स्तम्भय स्वाहा शतकोटि नमस्कृतः अधमत्कर्मणां दूरा दापतन्तिर्विडम्बना नाभिदेशोद्भवन्नाले ब्रह्मरन्ध्रप्रतिष्ठिते ध्यातमष्टदले पद्मे तत्त्वमेतत्फलप्रदम् तत्त्वमत्र चतुर्वर्णी चतुर्वर्णविमिश्रिता पञ्चवर्णक्रमध्याता सर्वकार्यकरी भवेत् क्षिप् ॐ स्वाहेति वर्णैः
कृतपञ्चाङ्गरक्षणः योऽभिध्यायेदिदं तत्त्वं वस्यास्तस्याखिलाः श्रियः पुरुषं बाधते बाढं तावत् क्लेशपरम्परा यावन्न मन्त्रराजोऽयं हृदि जागर्ति मूर्तिमान् व्याधिबन्धवधव्याला नलाम्भसम्भवं भयं क्षयं प्रयाति पार्श्वे स नामस्मरणमात्रतः यथा नादमयो योगी तथा चेत्तन्मयो भवेत् तदा न दुष्करं किञ्चित् कथ्यतेऽनुभवादिदम् इति श्रीजीरिकापल्ली स्वामी पार्श्वजिनस्तुतः श्रीमेरुतुङ्गसुरेस्तात् सर्वसिद्धिप्रदायकः जिरापल्ली प्रभुं पार्श्वं पार्श्वयक्षेण सेवितम् अर्चितं धरणेन्द्रेण पद्मावत्या प्रपूजितं सर्वमन्त्रमयं सर्वकार्यसिद्धिकरं परं ध्यायामि हृदयाम्भोजे भूतप्रेतप्रणाशकम् श्रीमेरुतुङ्गसुरीन्द्रः श्रीमत्पार्श्वप्रभो पुरः ध्यानस्थितिं हृदि ध्यायन् सर्वसिद्धिं लभेत् ध्रुवम् ॐ नमो देवदेवाय नित्यं भगवतेर्हते श्रीमते पार्श्वनाथाय सर्वकल्याणकारिणे ह्रीं रूपाय धरणेन्द्र पद्मावत्यर्चिताङ्घ्रये सिद्धातिशयकोटिभिः सहिताय महात्मने अट्टे मट्टे पुरोदुष्ट विवट्टे वर्णपङ्क्तिवत् दुष्टान् प्रेतपिशाचादीन् प्रणाशयति तेऽभिधा स्तम्भय स्तम्भय स्वाहा शतकोटिनमस्कृतः अधमत्कर्मणां दूरा दापतन्तिर्विडम्बना नाभिदेशोद्भवन्नाले ब्रह्मरन्ध्रप्रतिष्ठिते ध्यातमष्टदले पद्मे तत्त्वमेतत्फलप्रदम् तत्त्वमत्र चतुर्वर्णी चतुर्वर्णविमिश्रिता पञ्चवर्णक्रमध्याता सर्वकार्यकरी भवेत् क्षिप् ॐ स्वाहेति वर्णैः कृतपञ्चाङ्गरक्षणः योऽभिध्यायेदिदं तत्त्वं वस्यास्तस्याखिलाः श्रियः पुरुषं बाधते बाढं तावत् क्लेशपरम्परा यावन्न मन्त्रराजोऽयं हृदि जागर्ति मूर्तिमान् व्याधिबन्धवधव्याला नलाम्भसम्भवं भयं क्षयं प्रयाति पार्श्वे स नामस्मरणमात्रतः यथा नादमयो योगी तथा चेत्तन्मयो भवेत् तदा न दुष्करं किञ्चित् कथ्यतेऽनुभवादिदम् इति श्रीजीरिकापल्ली स्वामी पार्श्वजिनस्तुतः श्रीमेरुतुङ्गसुरेस्तात् सर्वसिद्धिप्रदायकः जिरापल्ली प्रभुं पार्श्वं पार्श्वयक्षेण सेवितम् अर्चितं धरणेन्द्रेण पद्मावत्या प्रपूजितं सर्वमन्त्रमयं सर्वकार्यसिद्धिकरं परं ध्यायामि हृदयाम्भोजे भूतप्रेतप्रणाशकम् श्रीमेरुतुङ्गसुरीन्द्रः श्रीमत्पार्श्वप्रभो पुरः ध्यानस्थितिं हृदि ध्यायन् सर्वसिद्धिं लभेत् ध्रुवम् ॐ नमो देवदेवाय नित्यं भगवतेर्हते श्रीमते पार्श्वनाथाय सर्वकल्याणकारिणे ह्रीं रूपाय धरणेन्द्र पद्मावत्यर्चिताङ्घ्रये सिद्धातिशयकोटिभिः सहिताय महात्मने अट्टे मट्टे पुरोदुष्ट विवट्टे वर्णपङ्क्तिवत् दुष्टान् प्रेतपिशाचादीन् प्रणाशयति तेऽभिधा स्तम्भय स्तम्भय स्वाहा शतकोटिनमस्कृतः अधमत्कर्मणां दूरा दापतन्तिर्विडम्बना नाभिदेशोद्भवन्नाले ब्रह्मरन्ध्रप्रतिष्ठिते ध्यातमष्टदले पद्मे तत्त्वमेतत्फलप्रदम् तत्त्वमत्र चतुर्वर्णी चतुर्वर्णविमिश्रिता पञ्चवर्णक्रमध्याता सर्वकार्यकरी भवेत् क्षिप् ॐ स्वाहेति वर्णैः कृतपञ्चाङ्गरक्षणः योऽभिध्यायेदिदं तत्त्वं वस्यास्तस्याखिलाः श्रियः पुरुषं बाधते बाढं तावत् क्लेशपरम्परा यावन्न मन्त्रराजोऽयं हृदि जागर्ति मूर्तिमान् व्याधिबन्धवधव्याला नलाम्भसम्भवं भयं क्षयं प्रयाति पार्श्वे स नामस्मरणमात्रतः यथा नादमयो योगी तथा चेत्तन्मयो भवेत् तदा न दुष्करं किञ्चित् कथ्यतेऽनुभवादिदम् इति श्रीजीरिकापल्ली स्वामी पार्श्वजिनस्तुतः श्रीमेरुतुङ्गसुरेस्तात् सर्वसिद्धिप्रदायकः जिरापल्ली प्रभुं पार्श्वं पार्श्वयक्षेण सेवितम् अर्चितं धरणेन्द्रेण पद्मावत्या प्रपूजितं
सर्वमन्त्रमयं सर्वकार्यसिद्धिकरं परं ध्यायामि हृदयाम्भोजे भूतप्रेतप्रणाशकम् श्रीमेरुतुङ्गसुरीन्द्रः श्रीमत्पार्श्वप्रभो पुरः ध्यानस्थितिं हृदि ध्यायन् सर्वसिद्धिं लभेत् ध्रुवम्। ॐ नमो देवदेवाय नित्यं भगवतेर्हते श्रीमते पार्श्वनाथाय सर्वकल्याणकारिणे ह्रीं रूपाय धरणेन्द्र पद्मावत्यर्चिताङ्घ्रये सिद्धातिशयकोटिभिः सहिताय महात्मने अट्टे मट्टे पुरोदुष्ट विवट्टे वर्णपङ्क्तिवत् दुष्टान् प्रेतपिशाचादीन् प्रणाशयति तेऽभिधा स्तम्भय स्तम्भय स्वाहा शतकोटि नमस्कृतः अधमत्कर्मणां दूरा दापतन्तिर्विडम्बना नाभिदेशोद्भवन्नाले ब्रह्मरन्ध्रप्रतिष्ठिते ध्यातमष्टदले पद्मे तत्त्वमेतत्फलप्रदम् तत्त्वमत्र चतुर्वर्णी चतुर्वर्णविमिश्रिता पञ्चवर्णक्रमध्याता सर्वकार्यकरी भवेत्। क्षिप् ॐ स्वाहेति वर्णैः कृतपञ्चाङ्गरक्षणः योऽभिध्यायेदिदं तत्त्वं वस्यास्तस्याखिलाः श्रियः पुरुषं बाधते बाढं तावत् क्लेशपरम्परा यावन्न मन्त्रराजोऽयं हृदि जागर्ति मूर्तिमान् व्याधिबन्धवधव्याला नलाम्भसम्भवं भयं क्षयं प्रयाति पार्श्वे स नामस्मरणमात्रतः यथा नादमयो योगी तथा चेत्तन्मयो भवेत् तदा न दुष्करं किञ्चित् कथ्यतेनो भवादिदम् इति श्रीजीरिकापल्ली स्वामी पार्श्वजिनस्तुतः श्रीमेरुतुङ्गसुरेस्तात् सर्वसिद्धिप्रदायकः जिरापल्ली प्रभुं पार्श्वं पार्श्वयक्षेण सेवितम् अर्चितं धरणेन्द्रेण पद्मावत्या प्रपूजितं सर्वमन्त्रमयं सर्वकार्यसिद्धिकरं परं ध्यायामि हृदयाम्भोजे भूतप्रेतप्रणाशकम् श्रीमेरुतुङ्गसुरीन्द्रः श्रीमत्पार्श्वप्रभो पुरः ध्यानस्थितिं हृदि ध्यायन् सर्वसिद्धिं लभेत् ध्रुवम्। ॐ नमो देवदेवाय नित्यं भगवतेर्हते श्रीमते पार्श्वनाथाय सर्वकल्याणकारिणे ह्रीं रूपाय धरणेन्द्र पद्मावत्यर्चिताङ्घ्रये सिद्धातिशयकोटिभिः सहिताय महात्मने अट्टे मट्टे पुरोदुष्ट विवट्टे वर्णपङ्क्तिवत् दुष्टान् प्रेतपिशाचादीन् प्रणाशयति तेऽभिधा स्तम्भय स्तम्भय स्वाहा शतकोटि नमस्कृतः अधमत्कर्मणां दूरा दापतन्तिर्विडम्बना नाभिदेशोद्भवन्नाले ब्रह्मरन्ध्रप्रतिष्ठिते ध्यातमष्टदले पद्मे तत्त्वमेतत्फलप्रदम् तत्त्वमत्र चतुर्वर्णी चतुर्वर्णविमिश्रिता पञ्चवर्णक्रमध्याता सर्वकार्यकरी भवेत्। क्षिप् ॐ स्वाहेति वर्णैः कृतपञ्चाङ्गरक्षणः योऽभिध्यायेदिदं तत्त्वं वस्यास्तस्याखिलाः श्रियः पुरुषं बाधते बाढं तावत् क्लेशपरम्परा यावन्न मन्त्रराजोऽयं हृदि जागर्ति मूर्तिमान् व्याधिबन्धवधव्याला नलाम्भसम्भवं भयं क्षयं प्रयाति पार्श्वे स नामस्मरणमात्रतः यथा नादमयो योगी तथा चेत्तन्मयो भवेत् तदा न दुष्करं किञ्चित् कथ्यतेनो भवादिदम् इति श्रीजीरिकापल्ली स्वामी पार्श्वजिनस्तुतः श्रीमेरुतुङ्गसुरेस्तात् सर्वसिद्धिप्रदायकः जिरापल्ली प्रभुं पार्श्वं पार्श्वयक्षेण सेवितम् अर्चितं धरणेन्द्रेण पद्मावत्या प्रपूजितं सर्वमन्त्रमयं सर्वकार्यसिद्धिकरं परं ध्यायामि हृदयाम्भोजे भूतप्रेतप्रणाशकम् श्रीमेरुतुङ्गसुरीन्द्रः श्रीमत्पार्श्वप्रभो पुरः ध्यानस्थितिं हृदि ध्यायन् सर्वसिद्धिं लभेत् ध्रुवम्। ॐ नमो देवदेवाय नित्यं भगवतेर्हते श्रीमते पार्श्वनाथाय सर्वकल्याणकारिणे ह्रीं रूपाय धरणेन्द्र पद्मावत्यर्चिताङ्घ्रये सिद्धातिशयकोटिभिः सहिताय महात्मने अट्टे मट्टे पुरोदुष्ट विवट्टे वर्णपङ्क्तिवत् दुष्टान् प्रेतपिशाचादीन् प्रणाशयति तेऽभिधा स्तम्भय स्तम्भय स्वाहा शतकोटि नमस्कृतः अधमत्कर्मणां दूरा दापतन्तिर्विडम्बना नाभिदेशोद्भवन्नाले ब्रह्मरन्ध्रप्रतिष्ठिते
ध्यातमष्टदले पद्मे तत्त्वमेतत्फलप्रदम्। तत्त्वमत्र चतुर्वर्णी चतुर्वर्णविमिश्रिता पञ्चवर्णक्रमध्याता सर्वकार्यकरी भवेत्। क्षिप् ॐ स्वाहेति वर्णैः कृतपञ्चाङ्गरक्षणः योऽभिध्यायेदिदं तत्त्वं वस्यास्तस्याखिलाः श्रियः। पुरुषं बाधते बाढं तावत् क्लेशपरम्परा यावन्न मन्त्रराजोऽयं हृदि जागर्ति मूर्तिमान्। व्याधिबन्धवधव्याला नलाम्भसम्भवं भयं क्षयं प्रयाति पार्श्वे स नामस्मरणमात्रतः। यथा नादमयो योगी तथा चेत्तन्मयो भवेत् तदा न दुष्करं किञ्चित् कथ्यतेऽनुभवादिदम्। इति श्रीजीरिकापल्ली स्वामी पार्श्वजिनस्तुतः श्रीमेरुतुङ्गसुरेस्तात् सर्वसिद्धिप्रदायकः। जिरापल्ली प्रभुं पार्श्वं पार्श्वयक्षेण सेवितम् अर्चितं धरणेन्द्रेण पद्मावत्या प्रपूजितं। सर्वमन्त्रमयं सर्वकार्यसिद्धिकरं परं ध्यायामि हृदयाम्भोजे भूतप्रेतप्रणाशकम्। श्रीमेरुतुङ्गसुरीन्द्रः श्रीमत्पार्श्वप्रभो पुरः ध्यानस्थितिं हृदि ध्यायन् सर्वसिद्धिं लभेत् ध्रुवम्। ॐ नमो देवदेवाय नित्यं भगवतेर्हते श्रीमते पार्श्वनाथाय सर्वकल्याणकारिणे ह्रीं रूपाय धरणेन्द्र पद्मावत्यर्चिताङ्घ्रये सिद्धातिशयकोटिभिः सहिताय महात्मने। अट्टे मट्टे पुरोदुष्ट विवट्टे वर्णपङ्क्तिवत् दुष्टान् प्रेतपिशाचादीन् प्रणाशयति तेऽभिधा। स्तम्भै स्तम्भै स्वाहा शतकोटिनमस्कृतः अधमत्कर्मणां दूरा दापतन्तिर्विडम्बना। नाभिदेशोद्भवन्नाले ब्रह्मरन्ध्रप्रतिष्ठिते ध्यातमष्टदले पद्मे तत्त्वमेतत्फलप्रदम्। तत्त्वमत्र चतुर्वर्णी चतुर्वर्णविमिश्रिता पञ्चवर्णक्रमध्याता सर्वकार्यकरी भवेत्। क्षिप् ॐ स्वाहेति वर्णैः कृतपञ्चाङ्गरक्षणः योऽभिध्यायेदिदं तत्त्वं वस्यास्तस्याखिलाः श्रियः। पुरुषं बाधते बाढं तावत् क्लेशपरम्परा यावन्न मन्त्रराजोऽयं हृदि जागर्ति मूर्तिमान्। व्याधिबन्धवधव्याला नलाम्भसम्भवं भयं क्षयं प्रयाति पार्श्वे स नामस्मरणमात्रतः। यथा नादमयो योगी तथा चेत्तन्मयो भवेत् तदा न दुष्करं किञ्चित् कथ्यतेऽनुभवादिदम्। इति श्रीजीरिकापल्ली स्वामी पार्श्वजिनस्तुतः श्रीमेरुतुङ्गसुरेस्तात् सर्वसिद्धिप्रदायकः। जिरापल्ली प्रभुं पार्श्वं पार्श्वयक्षेण सेवितम् अर्चितं धरणेन्द्रेण पद्मावत्या प्रपूजितं। सर्वमन्त्रमयं सर्वकार्यसिद्धिकरं परं ध्यायामि हृदयाम्भोजे भूतप्रेतप्रणाशकम्। श्रीमेरुतुङ्गसुरीन्द्रः श्रीमत्पार्श्वप्रभो पुरः ध्यानस्थितिं हृदि ध्यायन् सर्वसिद्धिं लभेत् ध्रुवम्। ॐ नमो देवदेवाय नित्यं भगवतेर्हते श्रीमते पार्श्वनाथाय सर्वकल्याणकारिणे ह्रीं रूपाय धरणेन्द्र पद्मावत्यर्चिताङ्घ्रये सिद्धातिशयकोटिभिः सहिताय महात्मने। अट्टे मट्टे पुरोदुष्ट विवट्टे वर्णपङ्क्तिवत् दुष्टान् प्रेतपिशाचादीन् प्रणाशयति तेऽभिधा। स्तम्भै स्तम्भै स्वाहा शतकोटिनमस्कृतः अधमत्कर्मणां दूरा दापतन्तिर्विडम्बना। नाभिदेशोद्भवन्नाले ब्रह्मरन्ध्रप्रतिष्ठिते ध्यातमष्टदले पद्मे तत्त्वमेतत्फलप्रदम्। तत्त्वमत्र चतुर्वर्णी चतुर्वर्णविमिश्रिता पञ्चवर्णक्रमध्याता सर्वकार्यकरी भवेत्। क्षिप् ॐ स्वाहेति वर्णैः कृतपञ्चाङ्गरक्षणः योऽभिध्यायेदिदं तत्त्वं वस्यास्तस्याखिलाः श्रियः। पुरुषं बाधते बाढं तावत् क्लेशपरम्परा यावन्न मन्त्रराजोऽयं हृदि जागर्ति मूर्तिमान्। व्याधिबन्धवधव्याला नलाम्भसम्भवं भयं क्षयं प्रयाति पार्श्वे स नामस्मरणमात्रतः। यथा नादमयो योगी तथा चेत्तन्मयो भवेत् तदा न दुष्करं किञ्चित् कथ्यतेऽनुभवादिदम्।
इति श्रीजीरिकापल्ली स्वामी पार्श्वजिनस्तुतः श्रीमेरुतुङ्गसुरेस्तात् सर्वसिद्धिप्रदायकः। जिरापल्ली प्रभुं पार्श्वं पार्श्वयक्षेण सेवितम् अर्चितं धरणेन्द्रेण पद्मावत्या प्रपूजितं। सर्वमन्त्रमयं सर्वकार्यसिद्धिकरं परं ध्यायामि हृदयाम्भोजे भूतप्रेतप्रणाशकम्। श्रीमेरुतुङ्गसुरीन्द्रः श्रीमत्पार्श्वप्रभो पुरः ध्यानस्थितिं हृदि ध्यायन् सर्वसिद्धिं लभेत् ध्रुवम्। ॐ नमो देवदेवाय नित्यं भगवतेर्हते श्रीमते पार्श्वनाथाय सर्वकल्याणकारिणे ह्रीं रूपाय धरणेन्द्र पद्मावत्यर्चिताङ्घ्रये सिद्धातिशयकोटिभिः सहिताय महात्मने। अट्टे मट्टे पुरोदुष्ट विवट्टे वर्णपङ्क्तिवत् दुष्टान् प्रेतपिशाचादीन् प्रणाशयति तेऽभिधा। स्तम्भय स्तम्भय स्वाहा शतकोटि नमस्कृतः अधमत्कर्मणां दूरा दापतन्तिर्विडम्बना। नाभिदेशोद्भवन्नाले ब्रह्मरन्ध्रप्रतिष्ठिते ध्यातमष्टदले पद्मे तत्त्वमेतत्फलप्रदम्। तत्त्वमत्र चतुर्वर्णी चतुर्वर्णविमिश्रिता पञ्चवर्णक्रमध्याता सर्वकार्यकरी भवेत्। क्षिप् ॐ स्वाहेति वर्णैः कृतपञ्चाङ्गरक्षणः योऽभिध्यायेदिदं तत्त्वं वस्यास्तस्याखिलाः श्रियः। पुरुषं बाधते बाढं तावत् क्लेशपरम्परा यावन्न मन्त्रराजोऽयं हृदि जागर्ति मूर्तिमान्। व्याधिबन्धवधव्याला नलाम्भसम्भवं भयं क्षयं प्रयाति पार्श्वे स नामस्मरणमात्रतः। यथा नादमयो योगी तथा चेत्तन्मयो भवेत् तदा न दुष्करं किञ्चित् कथ्यतेऽनुभवादिदम्। इति श्रीजीरिकापल्ली स्वामी पार्श्वजिनस्तुतः श्रीमेरुतुङ्गसुरेस्तात् सर्वसिद्धिप्रदायकः। जिरापल्ली प्रभुं पार्श्वं पार्श्वयक्षेण सेवितम् अर्चितं धरणेन्द्रेण पद्मावत्या प्रपूजितं। सर्वमन्त्रमयं सर्वकार्यसिद्धिकरं परं ध्यायामि हृदयाम्भोजे भूतप्रेतप्रणाशकम्। श्रीमेरुतुङ्गसुरीन्द्रः श्रीमत्पार्श्वप्रभो पुरः ध्यानस्थितिं हृदि ध्यायन् सर्वसिद्धिं लभेत् ध्रुवम्।